वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति त्रयस्त्रिंशत्तमं सत्रम्। पूर्वतने सत्रे वयं शुद्धिकौमुदी पुस्तके 19-100 पृष्ठे मम मरणस्य भीतिः सर्वथा नास्ति इत्यस्य परिशीलनं कृतवन्तः। निर्णयमपि कृतवन्तः। मरणस्य भीतिः इति न वक्तव्यं, मरणात् भीतिः इति वक्तव्यम् इति। अद्य ततः अग्रिमं वाक्यं परिशीलयामः। सप्ताहत्रयात् प्रवृत्तः प्रशिक्षणवर्गः अद्य समाप्यते। कस्मिंश्चित् नगरे एकः प्रशिक्षणवर्गः आयोजितः आसीत्। तस्य वर्गस्य समारोपकार्यक्रमः प्रवर्तमानः अस्ति। कश्चन इतिवृत्तं वदन् इव एतद्वाक्यं वदति। सप्ताहत्रयात् प्रवृत्तः प्रशिक्षणवर्गः अद्य समाप्तिं गच्छति अथवा अद्य समाप्यते इति वदन् अस्ति। सप्ताहत्रयात् प्रवृत्तः इति न वक्तव्यम्। किं वक्तव्यं तर्हि? कथं प्रयोक्तव्यम् इति चेत् सप्ताहत्रयं प्रवृत्तः इति प्रयोक्तव्यम्। सप्ताहत्रयात् इति पंचमी विभक्तेः प्रयोगः न करणीयः, अपितु सप्ताहत्रयं प्रवृत्तः इति द्वितीया विभक्तेः प्रयोगः करणीयः। अग्रे लिखति ग्रन्थकारः, वर्गः अतीते सप्ताहत्रये प्रतिदिनम् अपि आसीत् एव। अतः सप्ताहत्रय शब्दस्य कालाध्वनोरत्यन्तसंयोगे इति सूत्रेण द्वितीया अत्यन्तसंयोगत्वात्। कालाध्वनोः अत्यन्तसंयोगे इति एकं सूत्रम् अस्ति। कालस्य तथा च अध्वनः, अध्वा नाम मार्गः, मार्गस्य च अत्यन्तसंयोगः अस्ति चेत्, इत्युक्ते निरन्तरम् अस्ति चेत् तत्र द्वितीया विभक्तिः प्रयोक्तव्या इति सूत्रम् अस्ति। अतः इदानीं सप्ताहत्रयं वर्गः प्रवृत्तः, इत्युक्ते वर्गः प्रथमदिने आरब्धः, ततः 21 दिनपर्यन्तमपि, सप्ताहत्रयं नाम 21 दिनानि, तावत्पर्यन्तमपि वर्गः निरन्तरं प्रवृत्तः, अत्यन्तसंयोगः अस्ति, प्रतिदिनमपि प्रवृत्तः अस्ति। तादृशे प्रसङ्गे द्वितीया विभक्तेः एव प्रयोगः करणीयः। अतः सप्ताहत्रयं प्रवृत्तः। अहं पूर्वतनकक्षायाम् एतमपि विषयम् उक्तवान्। अत्र अस्माकम् इतोपि सौकर्यसिद्धये, स्पष्टतासिद्धये यावत् इति योजयितुं शक्नुमः। सप्ताहत्रयं यावत् प्रशिक्षणवर्गः प्रवृत्तः। एवं कथनेन इतोपि स्पष्टं भवति। अतः सप्ताहत्रयं प्रवृत्तः प्रशिक्षणवर्गः अद्य समाप्यते इति वक्तव्यम्। ततः
अग्रिमं वाक्यं परिशीलयामः। दशवादनात् अनन्तरं सः गृहे न भवति। कश्चन जनः अस्ति, कार्यकर्ता, सः सार्धनववादने 10वादने वा कार्यालयं गच्छति। तस्य विषये एतद् वाक्यम् उच्यते। सः दशवादनात् अनन्तरं गृहे न भवति। अत्र अनन्तरम् इत्यस्य प्रयोगः अस्ति। पूर्वं पञ्चमी विभक्तिः अस्ति। प्रयोगः शुद्धः वा इति प्रश्नः। दशवादनात् अनन्तरम् इति प्रयोगः न दोषाय। इत्युक्ते अनन्तरम् इति शब्दस्य प्रयोगः अस्ति चेत् पूर्वं पञ्चमी विभक्तेः प्रयोगः न दोषाय इति तात्पर्यम्। अनन्तरशब्दयोगे पञ्चमी प्राचीनैः बहुधा प्रयुक्ता एव। सामान्यतः वयं अनन्तरम् इत्यस्य शब्दस्य प्रयोगः अस्ति चेत् पूर्वं षष्ठी विभक्तेः प्रयोगं कुर्मः। कार्यक्रमस्य अनन्तरं भवान् मिलतु। कार्यक्रमस्य अनन्तरं भोजनव्यवस्था अस्ति। सामान्यतः षष्ठीं वदामः। अत्र वाक्ये दशवादनात् अनन्तरम् इति पञ्चमी विभक्तेः प्रयोगः कृतः अस्ति। प्रयोगः शुद्धः वा इति प्रश्नः। उत्तरमस्ति दशवादनात् अनन्तरम् इति प्रयोगः न दोषाय। एवं पञ्चमी विभक्तेः प्रयोगः प्राचीनैः शिष्टैः अपि बहुधा कृतः एव। कथम् इति चेत् तद्यथा पुराणपत्रापगमात् अनन्तरं। कालिदासः रघुवंशे पुराणपत्रापगमात् अनन्तरं। लतायां यानि पुराणानि नाम पुरातनानि पत्राणि आसन् तेषाम् अपगमनात् अनन्तरं नूतनं पत्रमागतं किमपि अग्रे अस्ति। अतः अत्र पुराणपत्रापगमात् अनन्तरम् अनन्तरशब्दात् पूर्वं पञ्चमी विभक्तिः प्रयुक्ता अस्ति। तथैव अथातो धर्मजिज्ञासा वेदाध्ययनात् अनन्तरम्। आचार्याः वेदाध्ययनात् अनन्तरं धर्मविषये जिज्ञासा उत्पन्ना अस्ति। अथातो धर्मजिज्ञासा वेदाध्ययनात् अनन्तरम्। अत्रापि अनन्तरशब्दात् पूर्वं वेदाध्ययनात् इति पञ्चमी विभक्तिः प्रयुक्ता अस्ति। अनन्तरं नीलात् अनन्तरश्चैत्रः। महाभारते भीष्मपर्वणि एवं कश्चन प्रयोगः अस्ति। नीलात् अनन्तरं चैत्रः। तथैव तत्र लोके अयम् अथ शब्दो वृत्तादनन्तरस्य प्रक्रियार्थे दृष्टः इति शाबरभाष्ये प्रथमसूत्रे एवं लिखितम् अस्ति। अतः किं सिद्धम् इति चेत् अनन्तरशब्दस्य प्रयोगः अस्ति चेत् ततः पूर्वं पञ्चमी विभक्तेः प्रयोगः क्रियते चेत् न दोषाय इति सिद्धम् अभवत्। अग्रिमं वाक्यं परिशीलयामः। पितुः उत्थानस्य अनन्तरं पुत्रः उत्तिष्ठति। पिता प्रथमम् उत्तिष्ठति,
पितुः उत्थानस्य अनन्तरं पुत्रः उत्तिष्ठति। उत्थानस्य अनन्तरम् इति प्रयोगः अपि न दोषाय। पूर्वं यानि उदाहरणानि दर्शितानि तेषु सर्वेषु पंचमी विभक्तेः प्रयोगः आसीत्, किन्तु अस्मिन् प्रयोगे उत्थानस्य अनन्तरम् इति अनन्तरशब्दात् पूर्वं षष्ठी विभक्तेः प्रयोगः कृतः अस्ति। एवं प्रयोगः अपि न दोषाय। उत्थानस्य अनन्तरम् इति प्रयोगः अपि न दोषाय। अनन्तरशब्दयोगे षष्ठी अपि प्रयुज्यते बहुधा। संबंधमात्रे षष्ठी, भाष्ये अपि प्रयोगः, तस्य अनन्तरं भाष्ये अपि प्रयोगः अस्ति। अन्येपि प्रयोगाः सन्ति। अन्ये प्रयोगाः यथा शुद्धिकौमुदी पुस्तके 20+100तमं पृष्ठम्। सुखस्यानन्तरं दुःखं, दुःखस्यानन्तरं सुखं। भारते शान्तिपर्वणि एषः श्लोकः अस्ति। सुखस्य अनन्तरं दुःखं, दुःखस्य अनन्तरं सुखम्। उभयत्रापि अनन्तरशब्दात् पूर्वं पंचमी विभक्तिः अस्ति। न क्षन्तव्यं, षष्ठी विभक्तिः अस्ति उभयत्रापि। अग्रे सर्गशेषप्रणयनात् विश्वयोनेरनन्तरं, कुमारसम्भवे कालिदासस्य प्रयोगः। अत्र तु विश्वयोनेः अनन्तरम् इति षष्ठी विभक्तेः प्रयोगः अस्ति। तर्हि अनन्तरशब्दः अस्ति चेत् तस्मात् पूर्वं पंचमी विभक्तिः अपि भवितुमर्हति, षष्ठी विभक्तिः अपि भवितुम् अर्हति इति निर्णयः। एतदतिरिच्य कुत्रचित् अनन्तरशब्दः समस्यते। कथम् इति चेत् दुर्जनं प्रथमं वन्दे, सज्जनं तदनन्तरं। किञ्चित् सुभाषितं तादृशमस्ति। दुर्जनं प्रथमं वन्दे, सज्जनं तदनन्तरम् इत्यादि प्रयोगदर्शनात् समासोऽपि भवति। अनन्तरशब्दः समासमपि प्राप्नोति। अतः अनन्तरशब्दयोगे त्रिधा गतिः। पंचमी विभक्तिः भवति चेत् तस्मात् अनन्तरम्, षष्ठी विभक्तिः भवति चेत् तस्य अनन्तरम्, समासः भवति चेत् तदनन्तरम्। तदनन्तरम् इत्यस्ति विग्रहवाक्यं यथा कथमपि कथ्यतां नाम। तस्मात् अनन्तरम् इति वदतु, तस्य अनन्तरम् इति वा वदतु। समस्तं पदं यदस्ति तत्र तु तदनन्तरम् इति सिद्धम् अभवत्। अतः त्रिधा अपि प्रयोगः अस्माभिः कर्तुं शक्यः। अग्रिमं वाक्यं, सः मां मूर्खम् इति भावयति। कश्चन अन्यस्य मुखात् किञ्चित् निन्दनं श्रुतवान्। आगत्य अन्यं वदन् अस्ति, सः मां मूर्खम् इति भावयति। मूर्खम् इति प्रयोगः असाधुः। अस्मिन् वाक्ये मूर्खम् इति प्रयोगः असाधुः। तर्हि किं वक्तव्यमासीत्? सः मां मूर्खः इति भावयति। मूर्खः इति
नाम प्रथमा विभक्तिः अपेक्षिता। मूर्खः इति भावयति इति प्रयोक्तव्यम्। किमर्थम् इति चेत् इति इति कश्चन निपातः, इति कश्चन निपातः। अव्ययेषु एव केषाञ्चित् अव्ययानां निपातः इति संज्ञा अस्ति। अतः इति कश्चन निपातः। सः कर्म अभिधत्ते, इति इत्येषः निपातः कर्म वदति। एवं निपातेन कर्मणः अभिधानात् मूर्खशब्दात् प्रथमा विभक्तिः। यदि कर्म अभिहितं न भवति तर्हि द्वितीया विभक्तिः अपेक्षिता भवति, किन्तु कर्म तु इदानीम् अभिहितमेव अस्ति। तस्मात् कारणात् मूर्खशब्दात् प्रथमा विभक्तिः। निपातेनाप्यभिहिते कर्मणि न कर्म विभक्तिः इति वामनस्य उक्तिः अत्र प्रमाणम्। कर्मणः अभिधानं निपातः अपि कर्तुम् अर्हति। निपातः यदि कर्मणः अभिधानं करोति तर्हि पुनः द्वितीया विभक्तेः प्रयोगः न भवति इति वामनेन उक्तमस्ति। क्रमादमुं नारद इत्यबोधिसः इति माघस्य प्रयोगोऽपि प्रसिद्धः। कृष्णः कदाचित् स्वनगरे आसीत्। कदाचित् आकाशात् किञ्चित् ज्योतिः अधः आगतम् अभवत्। किमेतदिति सः चिन्तितवान्। तेजसां राशिः, तादृशः राशिः आसीत्, किन्तु गच्छता कालेन शनैः अधः आगतम्। आगमनानन्तरं क्रमात् अमुं नारदः इति अबोधि सः। यः आगतः सः नारदः। तं नारदः इति कृष्णः अबोधि ज्ञातवान् इत्यस्य। क्रमादमुन् नारद इत्यबोधि सः इति माघस्य प्रयोगः प्रसिद्धः अस्ति। इत्युक्ते अधः आगतवन्तं क्रमात् अमुं नारदम् इत्यबोधि इति नास्ति। क्रमात् अमुं नारदः इति अबोधि प्रथमाविभक्तेः प्रयोगः अस्ति। एवमेव अस्मिन्नपि वाक्ये सः मां मूर्खः इति भावयति इत्येवं प्रथमाविभक्तेः प्रयोगः करणीयः। एतत् सम्बद्धमेव विवरणं, तादृशम् उदाहरणम् अग्रिममपि अस्ति। तं पंडितं भावयन्ति ते। एकं वाक्यमस्ति। कश्चन जनः अस्ति, गोविन्दः इति चिन्त्यताम्। तं ते पंडितं भावयन्ति। तं पंडितम् उभयत्रापि द्वितीया विभक्तिः अस्ति। अनन्तरं सः पंडितः इति भावयन्ति ते। जनाः किं भावयन्ति? सः पंडितः इति भावयन्ति। उभयत्रापि प्रथमा विभक्ति अस्ति, सः पंडितः इति। तं पंडितः इति भावयन्ति ते। तम् इत्यत्र द्वितीया विभक्ति अस्ति, पंडितः इत्यत्र प्रथमा विभक्ति अस्ति। तं पंडितः इति भावयन्ति ते। ग्रन्थकारः लिखति, तं पंडितं भावयन्ति ते, सः पंडितः इति भावयन्ति ते, तं पंडितः इति भावयन्ति ते। एतानि त्रिविधानि अपि वाक्यानि साधूनि एव। त्रिविधानि अपि वाक्यानि। प्रथमे वाक्ये तच्छब्द पंडित शब्दाभ्यां परा द्वितीया अस्ति। तं पंडितम् उभयत्रापि द्वितीया अस्ति। इति शब्दः नास्ति प्रथमवाक्ये। द्वितीये वाक्ये
तच्छब्द पंडित शब्दाभ्यां परा प्रथमा विभक्ति अस्ति सः पंडितः इति शब्द प्रयोगः इति अग्रे अस्ति। तृतीये तच्छब्दात् द्वितीया विभक्तिः पंडित शब्दात् प्रथमा विभक्तिः इति शब्द प्रयोगः अपि अस्ति। प्रथम वाक्यस्य विषये नाधिकं किमपि वक्तव्यम् अस्ति। तं पंडितं भावयन्ति, अधिकं किमपि वक्तव्यं नास्ति। द्वितीये वाक्ये इति शब्देन सः पंडितः इत्येतावान् भागः परामृष्टः भवति। अतः उभयतः अपि प्रथमा विभक्तिः। तृतीये वाक्ये पंडित शब्द मात्रं संगृहीतम् इति शब्देन। इति शब्दः कियन्तं भागं परामृशति इति प्रश्नः। पूर्वतनवाक्ये शब्दद्वयमपि परामृशति, अस्मिन् वाक्ये केवलम् एकं शब्दं परामृशति। अतः पंडित शब्दात् प्रथमा, तच्छब्दात् तो द्वितीया एव। तं पंडितः इति भावयन्ति ते इति वाक्ये। आहत्य किं सिद्धम् इति चेत् त्रिविधः प्रयोगः अपि शुद्धः एव इति निर्णयः। अग्रिमं वाक्यं परिशीलयामः। यः मृतः इति विभावितः सः जीवति। यः मृतः इति विभावितः सः जीवति। अत्रापि विभावितम् इति प्रयोक्तव्यम्। भावितं विभावितम् इत्यत्र यद्यपि कर्मणि क्त प्रत्ययः तथापि कर्मभूतस्य इति शब्दस्य अव्ययत्वात् भावितपदस्य औत्सर्गिकम् एकवचनं नपुंसकत्वञ्च। प्रयोक्त्रा तु मृतशब्दस्य भावितशब्दस्य च संबंधं कल्पयता पुंस्त्वं प्रयुक्तम्। मृतः विभावितः तयोः संबंधं कल्पयित्वा तथा प्रयोगः कृतः। किन्तु तयोः न विशेषण विशेष्य संबंधः। अतः भावितपदस्य नपुंसकत्वम् एव। इत्युक्ते मध्ये इति शब्दः अस्ति, तस्मात् कारणात् भावितपदस्य नपुंसकत्वम् एव। अतः किं वाक्यं वक्तव्यम् अभवत् इति चेत् सः मृतः इति विभावितं। यः मृतः इति विभावितं सः जीवति इति प्रयोगः करणीयः। एतादृशानि अन्यानि अपि उदाहरणानि यथा अशुद्धं वाक्यं सेवा करणीया इति तेन उक्ता दोषः। शुद्धं वाक्यं सेवा करणीया इति तेन उक्तं। सो इति कथनेन समाप्तं भवति। अतः एव सेवा करणीया इति तेन उक्तम् औत्सर्गिकम् एकवचनं पुनः नपुंसकत्वम्। अतः सेवा करणीया इति तेन उक्तम्। पाठः करणीयः इति तेन स्मृतः इति उच्यते चेत् दोषः। पाठः करणीयः इति तेन स्मृतम्। यद्यपि पाठः करणीयः पुल्लिङ्गे किन्तु स्मृतः इति न भवति, मध्ये इति अस्ति। तस्मात् कारणात् पाठः करणीयः इति तेन स्मृतम्। वृक्षः कर्तनीयः इति तेन चिन्तितः इति न वक्तव्यम्। वृक्षः कर्तनीयः इति तेन चिन्तितम्। तर्हि सामान्यतः वयम् अवगन्तुं शक्नुमः, मध्ये इति शब्दस्य प्रयोगः अस्ति चेत्
अन्ते एकवचनं नपुंसकत्वं च भवति। अग्रिमं वाक्यमस्ति। कश्चन कार्यक्रमः अस्ति विद्यालये, तदा प्रधानाचार्यः सेवकम् उद्दिश्य वाक्यं वदति। छात्रान् अध्यापकान् इत्यादीन् आह्वय। बहवः छात्राः सन्ति, अध्यापकाः अपि सन्ति, इत्यादयः। इत्यादिपदेन विद्यालये कार्यं कुर्वन्तः नान् टीचिङ्ग् स्टाफ् इति वदन्ति किल, अन्ये तादृशाः अपि सन्ति। सर्वान् आह्वयतु इति ते वदन्तः सन्ति। छात्रान् अध्यापकान् इत्यादीन् आह्वय। अत्रापि छात्राः अध्यापकाः इत्यादीन् आह्वय इति प्रयोक्तव्यम्। इत्युक्ते छात्राः अध्यापकाः उभयत्रापि प्रथमाविभक्तिः, इत्यादीन् इत्यत्र तु द्वितीयाविभक्तिः। छात्राः अध्यापकाः इत्यादीन् आह्वय इति प्रयोक्तव्यम्। इत्यादि शब्देन ये गृह्यन्ते ते प्रथमा विभक्त्यन्तेन बोध्याः भवेयुः, न तो द्वितीयाद्यन्तेन। अपेक्षिता विभक्तिः तु इत्यादि शब्दोत्तरं योजनीय। इत्यादि शब्दोत्तरं योजनीया विभक्तिः। इत्युक्ते पूर्वं यावन्तः अपि शब्दाः भवन्तु, तेषां सर्वेषामपि शब्दानां प्रथमा विभक्तिः एव। अनन्तरं या विभक्तिः योजनीया अस्ति तां विभक्तिम् इत्यादिपदे योजयामः। अधो निर्दिष्टानि वाक्यानि परिशीलयत। अशुद्धमस्ति। रामं कृष्णम् इत्यादीन् आह्वय। सर्वत्र द्वितीयविभक्तिः प्रयुक्ता अस्ति, किन्तु शुद्धं वाक्यं भवति रामः कृष्णः इत्यादीन् आह्वय। रामः कृष्णः उभयत्रापि प्रथमविभक्तिः अस्ति, इत्यादीन् इति तत्र केवलं द्वितीयविभक्तिः अस्ति। रामः कृष्णः इत्यादीन् आह्वय। अनन्तरं रामेण कृष्णेन इत्यादिभिः कृतं किमपि कार्यमस्ति, कार्यं कृतमस्ति। केन कृतं प्रश्नः क्रियते, उत्तरम् उच्यते रामेण कृष्णेन इत्यादिभिः कृतम्। अत्रापि रामः कृष्णः इत्यादिभिः कृतम्। रामः कृष्णः उभयत्रापि प्रथमाविभक्ति एव। तृतीयाविभक्तिः कुत्र योजिता अस्ति? इत्यादिभिः। तत्र तृतीयाविभक्तिः प्रयुक्ता अस्ति। अनन्तरं रामाय कृष्णाय इत्यादिभ्यः देहि। चतुर्थी विभक्ति अस्ति, अत्रापि तथा न वक्तव्यं। रामः कृष्णः इत्यादिभ्यः देहि। इत्यादि शब्दस्य चतुर्थी विभक्तिः युज्यते, किन्तु रामशब्दस्य कृष्णशब्दस्य नास्ति। रामः कृष्णः इत्यादिभ्यः देहि। पंचमी विभक्तेः उदाहरणं रामात् कृष्णात् इत्यादिभ्यः आनय इति न वक्तव्यं। रामः कृष्णः इत्यादिभ्यः आनय। इत्यादि शब्दे केवलं पंचमी विभक्तिः। अनन्तरं तत् रामस्य कृष्णस्य इत्यादीनां गृहे अस्ति। अत्रापि तथैव तत् रामः कृष्णः इत्यादीनां गृहे अस्ति। नाम इत्यत्र केवलं षष्ठी विभक्तेः प्रयोगः। एवमेव रामे कृष्णे इत्यादिषु मम स्नेहः, सप्तमी विभक्तिः। अत्रापि रामः कृष्णः इत्यादिषु मम स्नेहः। एतेषु वाक्येषु इत्यादि शब्दं परिहृत्य
प्रभृति शब्द प्रयोग पुरस्सरं समासेन रामकृष्ण प्रभृतीन् रामकृष्ण प्रभृतिभिः इत्येवमादिरूपेण वाक्यविन्यासः अपि कर्तुं शक्यः। अतः मार्गद्वयं दर्शितम् अभवत्। प्रथमः मार्गः रामः कृष्णः गोविन्दः इत्यादि सर्वत्रापि प्रथमाविभक्तिः, अनन्तरम् इत्यादि शब्दः यः अस्ति तस्य शब्दस्य अपेक्षिता विभक्तिः योजनीया इति प्रथमः मार्गः। द्वितीयः मार्गः नाम सर्वेषां शब्दानां समासकरणम्, अन्ते अपेक्षिता विभक्तिः योजयितुं शक्या एव। एवं मार्गद्वयं दर्शितमस्ति। अग्रिमं वाक्यं पुस्तके 22,100तमं पृष्ठम्। आरक्षकाः चोरस्य हस्ते निगडं बद्धवन्तः। आरक्षकाः चोरस्य हस्ते निगडं बद्धवन्तः। चोरस्य हस्तं निगडेन बद्धवन्तः इति प्रयोगः उचितः। चोरस्य हस्तं निगडेन बद्धवन्तः इति वाक्यप्रयोगः उचितः। आरक्षकाः बन्धनकर्तारः, चोरस्य हस्तः कर्म अस्ति, अतः कर्मणः द्वितीया स्यात्। निगडः अत्र साधनं, साधनात् तृतीया स्यात्, अतः हस्तं निगडेन बद्धवन्तः इति वाक्यं साधु। हस्तम् इत्यत्र द्वितीया विभक्तिः, निगडेन इति तत्र तृतीया विभक्तिः, अतः हस्तं निगडेन बद्धवन्तः इति वाक्यं साधु। यदि चोरस्यैव कर्मत्वं, पूर्वतनवाक्ये हस्तम् इति हस्तस्य कर्मत्वम् उक्तम् अस्ति। यदि चोरस्य एव कर्मत्वं भवति न तु हस्तस्य, तदा तु आरक्षकाः चोरं हस्ते निगडेन बद्धवन्तः इति प्रयोगः स्यात्। पूर्वं हस्तम् इत्यासीत्, इदानीं हस्ते, चोरं हस्ते निगडेन बद्धवन्तः इति प्रयोगः स्यात्। बन्धनविषयीभूतस्य अङ्गस्य सप्तमी प्रयुज्यते शिष्टैः। बन्धनस्य विषयः यः भवति तस्य अङ्गस्य सप्तमी विभक्तेः प्रयोगः प्राचीनैः क्रियमाणः दृश्यते। कथम् इति चेत् केशेषु केशेषु गृहीत्वा इदं युद्धं प्रवृत्तम्। केशा केशि इति उच्यते। द्वे महिले, महिले एव इति न, द्वौ पुरुषौ अपि भवितुम् अर्हतः। एकस्य केशान् एकः गृह्णाति, अन्यस्य केशान् अन्यः गृह्णाति। केशाकेशि युद्धम् इति कथ्यते। केशाकेशि इत्यस्य विग्रहवाक्यम् उच्यते केशेषु केशेषु गृहीत्वा इदं युद्धं प्रवृत्तम्। केशेषु केशेषु इति सप्तमी विभक्तेः प्रयोगः कृतः अस्ति। अतः कर्म बंधन विषयीभूतस्य अंगस्य सप्तमी उक्ता अस्ति प्राचीनैः इत्यस्य उदाहरणं केशेषु केशेषु गृहीत्वा इदं युद्धं प्रवृत्तम् इति वाक्यम्। अतः साक्षात् कर्म यदस्ति तस्य कर्मणः द्वितीया विभक्तिः, विषयीभूतस्य च सप्तमी विभक्तिः। अतः चोरं हस्ते निगडेन बद्धवन्तः इति वाक्यं सिद्धं भवति। निगडं बद्धवन्तः इति प्रयोगः न युक्तः। निगडं बद्धवन्तः
इति प्रयोगः न युक्तः। निगडस्य कर्मता वक्तुः न अभिप्रेता। निगडं बद्धवन्तः, निगडशब्दस्य कर्मत्वं वक्तुं न इष्टं। कर्मत्वं तु चोरस्य अथवा कदाचित् हस्तस्य भवितुमर्हति। चोरम् इति वक्तुं शक्यते, अथवा हस्तं निगडेन बद्धवन्तः इति वक्तव्यम्। प्रादेशिकभाषासु या आनुपूर्वी दृश्यते तद्बलात् एतादृशानि वाक्यानि प्रयुज्यन्ते कैश्चित् पदपदार्थसम्बन्धम् अविचिन्तयद्भिः अचिन्तयद्भिः। किन्तु वयं तु चिन्तयामः एव, अतः अस्माभिः तथा प्रयोगः न करणीयः। अग्रिमं वाक्यं, वटुः शिखां बध्नाति। बालः अस्ति, वटुः, तस्य दीर्घा शिखा अस्ति, वेदाध्ययनार्थम् उपवेष्टव्यं। तत्पूर्वं सः किं करोति इति चेत् वटुः शिखां बध्नाति। अयं प्रयोगः साधुः एव। शिथिलाः केशाः बध्यन्ते तेन। शिखां बध्नाति इत्यस्य अर्थः शिथिलान् केशान् बध्नाति इत्यर्थः। अत्र बन्धनं नाम आरचनं। शिथिलं विकीर्णं यदस्ति तत्सर्वम् एकत्र बध्नाति इत्युक्ते आरचयति। बन्धनं नाम आरचनं। पूर्ववाक्ये अपि बध्नातिः एव प्रयुक्तः, तथापि तत्र तस्य न अर्थः, सः एव नार्थः अपि। तस्य यः अर्थः सः एव नार्थः। अत्र चोरं निगडेन बद्धवन्तः, तत्र यथा बन्धनमस्ति तादृशं बन्धनं न। केशाः विकीर्णाः सन्ति, तेषाम् एकत्र आरचनं, सः अर्थः अत्र अस्ति। अतः वटुः शिखां बध्नाति, शिखां बध्नाति इति प्रयोगः युज्यते, द्वितीयविभक्तिः युज्यते। आरक्षकाः निगडं बद्धवन्तः इति तत्र निगडशब्दात् द्वितीयविभक्तिः न युज्यते। अग्रिमं वाक्यं, सः मित्रस्य हस्ते रक्षां बध्नाति। रक्षाबन्धनदिनं सन्निहितम् अस्ति। तस्मिन् दिने बहवः जनाः मित्राणां हस्ते रक्षां बध्नन्ति। सः मित्रस्य हस्ते रक्षां बध्नाति इति वाक्यमस्ति। अयमपि प्रयोगः साधुः एव। बन्धनक्रियायां रक्षायाः साधनत्वं स्यात् खलु। निगडेन हस्तं बध्नाति इत्येतस्मिन् वाक्ये इव निगडेन हस्तं बध्नाति, निगडस्य तत्र साधनत्वम् उक्तमासीत्। इदानीं रक्षाशब्दस्य रक्षां बध्नाति इति कथं रक्षया इति वक्तव्यं खलु इति प्रश्नः भवति। बन्धनक्रियायां रक्षायाः साधनत्वं स्यात् खलु इति भ्रमः मास्तु। अत्र बध्नातेः धारणम् इति अर्थः। बन्धनं करोति इत्युक्ते कः अर्थः? तस्य हस्ते धारयति इत्यर्थः। धारणम् इति अर्थः। धारणक्रियायां रक्षायाः कर्मत्वमेव। रक्षासूत्रस्यापि धारणक्रियायां कर्मत्वमेव। अतः सः मित्रस्य हस्ते रक्षां बध्नाति अथवा रक्षासूत्रं बध्नाति इति द्वितीयायाः प्रयोगे न दोषः। अग्रिमं वाक्यं, कर्मकरः ग्रन्थिं बध्नाति। ग्रन्थिं बध्नाति, अयमपि प्रयोगः साधुः एव। कर्मकरः ग्रन्थिं बध्नाति,
एषः प्रयोगः अपि साधुः एव। ग्रन्थिं बध्नाति इति प्रयोगः बहुधा श्रूयते लोके। यत्किञ्चित् कार्यकरणसमये पुस्तकानि कुत्रापि प्रेषणीयानि सन्ति, 4 पुस्तकानि एकत्र स्थापयामः, रज्जुं स्वीकुर्मः, अनन्तरं तत्र रज्जुम् एवं कुर्मः, अनन्तरं ग्रन्थिं बध्नातु इति वदामः। एतादृशवाक्यानि वयं प्रयुञ्ज्महे। अतः एव ग्रन्थिं बध्नाति इति प्रयोगः बहुधा श्रूयते लोके। अत्र बध्नातेः रचनम् इत्यर्थः। रचनक्रियायां ग्रन्थेः कर्मत्वम्। अतः यत्र रचनम् इति अर्थः भवति तत्र चेत् कर्मत्वं सिद्ध्यति, अन्यथा तु कर्मत्वं न सिद्ध्यति। द्वितीयायाः कथनं दोषाय भवति। अन्तिमं वाक्यम् अस्मिन् पृष्ठे। बालः स्तम्भे रज्जुं बध्नाति। बालः स्तम्भे रज्जुं बध्नाति। अयमपि प्रयोगः साधु। यद्यपि अत्र बन्धधातोः एव प्रयोगः अस्ति, रज्जोः उपयोगः अपि अस्ति, तथापि रज्ज्वाः न तृतीया। तत्र कारणं तु धातोः अर्थः। अत्र बन्धनं नाम एकदेशे योजनं। तस्यां क्रियायां रज्जोः एव कर्मत्वम्। एवं बन्धधातोः प्रयोगाः विविधेषु अर्थेषु संभवन्ति। अतः अर्थं विविच्य कस्य पदस्य कर्मत्वं, कस्य साधनत्वम् इत्यादयः अंशाः निर्णेतव्याः। बालः स्तम्भे रज्जुं बध्नाति। वृक्षे अश्वं बध्नाति। अनुवाद प्रसंगे बहुत्र एतादृशवाक्यं प्रयोक्तव्यं भवति। कश्चन अश्वारोहः अस्ति, सः सुदूरम् अश्वेन गतवान्, श्रान्तः अभवत्। एकत्र सः एकं वृक्षं दृष्टवान्। वृक्षे अश्वं बध्नाति। एतादृशेव प्रयोगः। स्तम्भे रज्जुं बध्नाति यथा अस्ति तद्वदेव वृक्षे अश्वं बध्नाति। सः प्रयोगः अपि युज्यते, तत्रापि दोषः नास्ति। अग्रिमवाक्यम् अग्रिमे सत्रे परिशीलयामः। नमो नमः।